शिवाय ॐ शिवकवच स्तोत्रम् विनियोगः अस्य शिवकवच स्तोत्रम् मन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप छन्दः श्री सदाशिवरुद्रो देवता ह्रीं क्लीं बीजम् श्री सदाशिव प्रीत्यर्थे शिवकवच स्तोत्र जपे विनियोगः ॐ नमः शिवाय ध्यानम् वज्रदंष्ट्रम् त्रिनयनम् कालकण्ठमरिन्दमम् सहस्रकरमत्युग्रम् वन्दे शम्भुम् उमापतिम् अथापरम् सर्वपुराणगुह्यम् निःशेषपापौघहरम् पवित्रम् जयप्रदम् सर्वविपत्प्रमोचनम् वक्ष्यामि शैवम् कवचम् हितायते ऋषभ उवाच नमस्कृत्यम् महादेवम् विश्वव्यापिनमीश्वरम् वक्ष्ये शिवमयम् वरम सर्वरक्षाकरम् नृणाम् शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम् हृत्पुण्डरीकान्तसन्निविष्टम् स्वतेजसा व्याप्तनभूवकाशम् अतीन्द्रियम् सूक्ष्ममनन्तमाद्यम् ध्यायेत्परानन्दमयम् महेशम् ध्यानावधूता अखिलकर्मबन्धः चिरम् चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुरयात् कवचेन रक्षाम् माम् पातु देवोऽखिल देवतात्मा संसारकूपे पतितम् गभीरे यन्नाम दिव्यम् वरमन्त्रमूलम् धुनोतु मे सर्वमघम् हृदि स्थम् सर्वत्र माम् रक्षतु विश्वमूर्ति ज्योतिर्मयानन्दघनश्चिदात्मा आणूरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात् यो भूस्वरूपेण विभर्ति विश्वम् पायात् स भूमेर्गिरिशोष्टमूर्तिः योपाम् स्वरूपेण नृणाम् करोति सञ्जीवनम् सोऽवतु माम् जलेभ्यः कल्पावसाने भुवनामि दग्ध्वा सर्वाणि यो नृत्यतु भूरि लीलः सकालरुद्रोवतु माम् दवाग्नेः वात्यादिभीतेरखिलाच्च तापात् प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्याम् स्थितम् रक्षतु मामजस्त्रम् कुठारवेदाङ्कुशपाशशूल कपालढक्काक्षगुणान् दधानः चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायाधघोरो दिशि दक्षिणास्यम् कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः त्र्यक्षश्चतुर्वक्त्र उरुप्रभावः सद्योधिजातो वतु माम् प्रतीच्याम् वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्पसमानवर्णः
त्रिलोचनश्चारुचतुर्मुखो माम् पायादुदीत्याम् दिशिवाम देवः वेदाभयिष्टाङ्कुशपाशटङ्क कपालढक्काक्षकशूलपाणिः सितद्युतिः पञ्चमुखो वतानम् आमीशान् ऊर्ध्वम् परमप्रकाशः मूर्धानमव्यान मम चन्द्रमौलिः भालम् ममाव्यादघभालनेत्रः नेत्रे ममाव्यादभगनेत्रहारी नासाम् सदा रक्षतु विश्वनाथः पायाच्युतौ मे श्रुतिगीतकीर्तिः कपोलमव्यात सततम् कपाली वक्त्रम् सदा रक्षतु पञ्चवक्त्रो जिह्वाम् सदा रक्षतु वेदजिह्वः कण्ठम् गिरीशो वतु नीलकण्ठः पाणिद्वयम् पातु पिनाकपाणिः दोर्मूलमव्यानममधर्मबाहुः वक्षः स्थलम् दक्षमखान्तकोऽव्यात् ममोदरम् पातु गिरीन्द्रधन्वा मध्यम् ममाव्यान्मदनान्तकारी हेरम्बतातु मम पातु नाभिम् पायात्कटीम् धूर्जटिरीश्वरूमि ऊरुद्वयम् पातु कुबेरमित्रो जानुद्वयम् मे जगदीश्वरोऽव्यात् जङ्घायुगम् पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः महेश्वरः पातु दिनादिया मे माम् मध्यया मे वतु वामदेवः त्रिलोचनः पातु तृतीयया मे वृषध्वजः पातु दिनान्त्यया मे पायान्निषादौ शशिशेखरो माम् गङ्गाधरो रक्षतु माम् निशीथे गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम् अन्तःस्थितम् रक्षतु शङ्करो माम् स्थाणुः सदा पातु बहिःस्थितम् माम् तदन्तरे पातु पतिः पशूनाम् सदा शिवो रक्षतु माम् समन्तात् तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तम् प्रमथाधिनाथः वेदान्तवेद्यो वतु माम् निषण्णम् मामव्ययः पातु शिवः शयानम् मार्गेषु माम् रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः कलपान्तकाटूपपटुप्रकोपस्फुटाट्टहासोच्चलिताण्डकोशः घोरारिसेनार्णवदुर्निवार महाभयाद्रक्षतु वीरभद्रः पत्यश्वमातङ्गरथावरूढः सहस्रलक्षायुतकोटिभीषणम् अक्षौहिणीनाम् शतमाततायिनाम् छिन्द्यान्यमृडो घोरकुठारधारया निहन्तु दस्यून प्रलयानलार्चिः ज्वलस्त्रिशूलम् त्रिपुरान्तकस्य शार्दूलसिंहः क्षवृकादिहिंस्त्रान् सन्त्रासयत्वीषधनुः पिनाकः दुःस्वप्न दुःशकुन दुर्गति दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुःसह दुर्यशांसि उत्पाततापविषभीतिमसद्ग्रहातिः व्याधीश्य नाशयतु मे जगताम् अधीशः ऋषभ उवाच इत्येतत्कवचम् शैवम्
वरदं व्याहृतं मया सर्वबाधा प्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः शैवं कवचं उत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुः प्राप्तमृत्युर्वा महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनम् सौमङ्गल्यविवर्धनम् यो धत्ते कवचं शैवं स देवैरपि पूज्यते महापातकसङ्घातैः मुच्यते चोपपातकैः देहान्ते मुक्तिमाप्नोति शिववरमानुभावतः त्वमपि श्रद्धया वत्स शैवं कवचम् उत्तमम् धारयस्व मया दत्तम् सद्यः श्रेयो ह्यवाप्स्यसि सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिव सूनवे ददौ शङ्खम् महारावम् खड्गम् चारिनिषूदनम् पुनश्च भस्म सम्मन्त्र्य तदङ्गम् परितोष्पृशत् गजानाम् षट्सहस्रस्य त्रिगुणस्य बलम् ददौ भस्मप्रभावात् सम्प्राप्त बलैश्वर्यधृतिस्मृतिः स राजपुत्रः शुशुभे शरदर्क इव श्रिया तमाह प्राञ्जलिम् भूयः स योगी नृपनन्दनम् एष खड्गो मया दत्तः तपोमन्त्रानुभावितः शितधारमिमम् खड्गम् यस्यै दर्शयसि स्फुटम् स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम् अस्य शङ्खस्य निर्ह्लादम् ये शृण्वन्ति तवाहितः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः खड्गशङ्खाविमौ दिव्यौ परसैन्यविनाशनौ आत्मसैन्यस्य पक्षाणाम् शौर्यतेजो विवर्धनौ एतयोश्च प्रभावेण शैवेन कवचेन च त्रिषट्सहस्रनागानाम् बलेन महतापि च भस्मधारणसामर्थ्यः अच्छत्रुसैन्यम् विजेष्यसि प्राप्य सिंहासनम् पेत्र्यम् गोप्तासि पृथिवीमिमास् इति भद्रायुषम् सम्यग् नुशास्य समात्रिकम् ताभ्याम् सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ इति श्रीस्कन्दपुराणे ब्रह्मोत्तरखण्डे शिवकवचम् समाप्तम्। ॐ नमः शिवाय।